येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं वयम् आगतवन्तः प्राग्हितीयप्रकरणे प्रतिजनातिभ्यः खञ् सत्यं न तज्जातम्। अस्माकम् आगत्य अर्धाधिकभागः समाप्तः इति मन्ये। अग्रिमं सूत्रं भक्तान्नः सत्यं न भक्तान्नः इति अग्रिमं सूत्रम्। भक्तात् नः इति तत्र भक्ते साधवः इति तत्र भक्तशब्दस्य कः अर्थः यदा वयं वदामः खलु यदा यदा भोजनार्थं यद् तद्भाक्तमिति भात् तदर्थं ये धान्यानि योग्यानि भवन्ति शालयः भाक्ताः शालयः इति उक्तम्। भाक्ताः शालयः इत्युक्ते भक्ते साधवः भाक्ताः शालयः इत्युक्ते भाक्तं भात् निर्माणार्थम् उपयुक्त धान्यम् इत्यर्थः। तदेव तस्मिन् अर्थे भक्ताद् भक्तशब्दाद् किं भवति सप्तम्यन्ताद् भक्तशब्दाद् साधुः इत्यर्थे न प्रत्ययः स्यात् इत्यर्थः। भक्तात् नः इति द्विपदं सूत्रं भक्तात् नः। तत्र किमस्ति सप्तम्यन्त मनोरमायामस्ति तद् मनोरमायां तस्य विवरणं दत्तम् अस्ति। सप्तम्यन्तात् इति पश्यतु सप्तम्यन्तात् साधुरित्यर्थे सप्तम्यन्तात् भक्तशब्दात् साधुरित्यर्थे न प्रत्ययः स्यात् इत्यर्थः। न प्रत्ययः भवति चेत् तत्र विशिष्टं किमपि नास्ति। भक्तानाम् आदिवृद्धिः भवति अणकारस्य लोपः भवति आ भवति भाक्ता आ यस्यति चेत् यकारलोपः भाक्त इति रूपम्। अग्रे अग्रिमं सूत्रं परिषदोऽन्यः। परिषदोऽन्यः परिषदः इति योगविभागात् नो अपि पारिषदः पर्षदः इति पाठान्तरं पार्षदः इति परिषदः विषये इतः पूर्वमपि एकं सूत्रमेवम् आगतमासीत् वयं च स्मरामः परिषदोऽन्यः इति। अत्र परिषत् शब्दः परिषदः न्यः इति द्विपदं सूत्रं परिषदः न्यः इति योगविभागः भवति। तेन परिषत् शब्दात् परिषदाकृतिरेषा तत्र भवताम् इति। तत्र किं भवति परिषदः इति एकं सूत्रं न्यः इति अपरं सूत्रं। प्रथमसूत्रे भक्ता नः इति न प्रत्ययस्य अनुवृत्तिं कृत्वा परिषत् शब्दात् न प्रत्ययः इति कृत्वा पारिषदः इति रूपं करोति।
अनन्तरं द्वितीयभागे ण्यप्रत्ययः भवति तस्वीकृत्य पारिषदः इति पारिषद्यः इति रूपं प्राप्नोति। इति रूपद्वयमस्ति। पारिषदः इत्यपि रूपमस्ति, पारिषद्यः इति रूपमपि अस्ति। पार्षदः इति कुत्रचित् पाठान्तरमपि दृश्यते इति उक्तं तथा। तर्हि एवमस्ति, परिषत् इति शब्दः तत्र विवरणं स्यात् मनोरमायां। सप्तम्यन्तात् साधुरित्यर्थे इति शेषः। परिषद इति प्रथमो योगः, परिषदः नः स्यात् इति, ततः ण्यः इति द्वितीयो योगः, परिषदः ण्यः स्यात् इत्यर्थः। इति एवं द्विधा तस्य अर्थः करणीयः। परिषदः नः इत्यपि अर्थः करणीयः, परिषदः ण्यः इत्यपि अर्थः करणीयः इति तत्र द्विधा रूपं भवति। तत्र भाष्यकारस्य मतानुसारम् एतदस्ति। तत्र सर्ववेदं पारिषदं हीतं शास्त्रं पारिषदाकृतिरेषा तत्र भवताम् इति तत्र वाक्यप्रयोगद्वयं महाभाष्यकारेण कृतमस्ति। तस्य आधारेण अस्मिन् योगविभागे तत्र प्रमाणम् इति तत्र दत्तमस्ति पुस्तके। स पार्षदै अनन्तरं पार्षदः इति पाठभेदस्य विषयेपि तत्र दत्तमस्ति। स पार्षदैरम्बरमापुपूरे इति जाम्बवती जये पाणिनि, जाम्बवती विजयमिति तत्र पाणिनेः एकं काव्यमस्ति, तत्र एवं प्रयोगः दत्तः अस्ति इति तदपि अत्र दत्तमस्ति। तर्हि विषय वैशिष्ट्यं किमपि नास्ति, रूपद्वयं भवति। यदि ण्यप्रत्ययः भवति चेत् परिषद् ण्य, परिषद् य आदिवृद्धि, पारिषद् य पारिषद्य इति रूपं भवति। न प्रत्ययः भवति योगविभागेन, तर्हि परिषद् इति शब्दः तथा न प्रत्ययः अ आदिवृद्धि, पारिषद् अ पारिषद इति रूपं भवति। एवम्। यदि पर्षदः इति पाठान्तरमस्ति चेत् पार्षदः इति रूपं भवति। पर्षदः इति करोति पाठान्तरं, तर्हि पार्षदः इति रूपं भवति। तावदेव तस्मिन् विषये वक्तव्यमस्ति। अग्रिमं सूत्रं कथादिभ्यष्टक् इति अग्रिमं सूत्रं। कथादि साधु इति अनुवर्तते, साधु इति सर्वत्र अनुवर्तते। स विषयः पूर्वोक्तप्रकारेण कथा, विकथा, विश्वकथा, संकथा, वितंडा, कुष्ठवित्, जनवाद, जनेवाद, वृत्तिसंग्रह, गुणगण, आयुर्वेद इत्यादि शब्दाः तत्र अन्तर्भूताः सन्ति। एतेभ्यः शब्देभ्यः किं भवति, तत्र एते कथादिगण पठितशब्दाः एतेभ्यः शब्देभ्यः किं भवति इति, कथादिभ्यः ठक् ठक् प्रत्ययः भवति। तत्र साधुः इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकादिति सर्वं यथा पूर्वं भवति। तदनन्तरं रूपमस्ति तत्र कथायां साधुः काथिकः इति रूपं। तत्र कथायां साधुः काथिकः, तत्र साधु इत्यर्थे कथायां साधुः, यः कथां वक्तुं निपुणः अस्ति सः काथिकः, कथां सम्यक् वक्तुं जानाति सः काथिकः। तर्हि कथा इति शब्दः, कथा इति शब्दात् ठक् प्रत्ययः,
आदिवृद्धि ककारलोपः ढकारस्य भवन्तः जानन्ति इकादेशः काथ इक यस्येति चैत्यकारलोप काथ इक काथिक इति भवति काथिकः एवं अन्यरूपाणि अपि दृष्टानि गुडादिभ्यः ष्ठञ् इति अग्रिमं सूत्रं गुडादिभ्यः ष्ठञ् गणः गुडादिगणः गुड कुल्माष सक्तु अपूप मांसौदन इक्षु वेणु संग्राम संघात संक्राम संवाह प्रवास निवास उपवास इति गुडादिगण पठित शब्दाः तेभ्यः शब्देभ्यः साधु इत्यर्थे किं भवति साधु इत्येव अर्थः तत्रापि साधु इत्यर्थे ठञ् प्रत्ययः भवति इत्यर्थः ठञ् प्रत्ययः भवति गुडादिगण पठित शब्देभ्यः सप्तम्यन्त गुडादिगण पठित शब्देभ्यः साधु इत्यर्थे ठञ् प्रत्ययः स्यात् ठञ् प्रत्ययः स्यात् इत्यर्थः गौडिकः इति उदाहरणं दत्तं गौडिकः गौडिकः इति गुडे साधुः गौडिकः गुडे साधुः गौडिकः गुडे साधुः गौडिकः कः अर्थः एकनिमेषः गौडिकः गुडे साधुः इत्युक्ते किमस्ति अरे इक्षुः भवति खलु इक्षुः इति किमस्ति इक्षुकाण्डः गन्ना तद् गुडनिर्माणार्थं साधु इक्षु तद् गौडिकः इक्षुः इक्षु मध्येपि क्वालिटी भवति गुणानुसारं तद् भवति तर्हि गुडे साधुः गौडिकः इति गुडं गुडम् अनन्तरं ठञ् प्रत्ययः तत्सर्वं प्रक्रिया सम्यक् तावदेव साक्तु गोयवः सक्तुषु सत्तु निर्माणाय योग्य यवः तद् किं भवति साक्तुकः इति भवति सक्तु प्लस ठञ् ठस्य स्थाने ककारः आदेशः इसु सुत्कान्तात् कः साक्तुको यवः इति पुनः किमस्ति पथ्यतिथि वसति स्वपतेर्ठञ् पथ्यतिथि वसति स्वपतेः ठञ् इति ठञ् प्रत्ययः ठञ् प्रत्ययस्य ठ इत्यस्य ईय आदेशः एय आदेशः एय आदेशः न आयनेयनीय न एय आदेशः भवति राइट एय आदेश आयनेय पाठे राइट आतिथेयं पाठेयम् इत्यादि सत्यं तर्हि पश्यतु तत्र किं किमस्ति तत्र पथ्यतिथि इति स्पष्टमस्ति के शब्दाः पथि अतिथि वसति स्वपति अन्यस्य पति नास्ति स्वपति इति कारणं तद् अनन्तरमेव तस्य यदा अन्यथा कष्टं भवति पथि अतिथि वसति स्वपति इति तत्र ठञ् प्रत्ययः अस्ति एतेभ्यः तत्र साधु इत्यर्थे तत्र यदा वयं पाथेयम् इति वदामः खलु पाथेयं भोजनकाले पाथेयं स्वीकृत्य गच्छतु इति वयं वदामः डिब्बा तदेव पाथेयम् इत्युक्ते डिब्बा तर्हि तत्र किमस्ति पथि साधु इत्यर्थे पाथेयं
पथि साधु इत्यर्थे पाथेयम् इति शब्दस्य निष्पत्ति। यत्र यात्रा भवति तस्मिन् समये खादितुं योग्यं खाद्यसामग्री पाथेयम्। पथि साधु इत्यर्थे पाथेयम् इति शब्दः। तत्र पथि पथिन् इति शब्दः धन्यप्रत्ययः टिलोपः पथ पुनः आदिवृद्धि पाथ ठ प्रत्ययस्य ए आदेशः पाथ एय पाथेय सुप्रत्यय अमादेशे पूर्वरूपे अमादेशे पाथेयम् इति रूपमस्ति। पाथेयम् इति रूपमस्ति। अद्य कविता न दृश्यते अद्य। अस्तु, आतिथेयम् इति अग्रिमं रूपम्। आतिथेयम् अतिथि अतिथि सत्कारः अतिथिषु साधु इत्यर्थे आतिथेयम् इति प्रयोगः। आतिथेयम् अतिथिषु अतिथिषु साधु। एवं प्रक्रिया तु समानम्। आदिवृद्धि ए आदेशः इति। वसति इति शब्दः अस्ति। वसति वसत्यां साधु वसनं वसति तत्र साधुः वासतेयी इति। वासतेयी रात्रि। वासतेयी रात्रि इत्यर्थः। वसनं वसति यत्र वासः भवति तत्र साधुः इति। वसनार्थं साधुः इत्यर्थः। इत्युक्ते रात्रि। रात्रि इत्यर्थे भवति। वसति इति शब्दात् वासतेयी इति शब्दः। अग्रिममस्ति स्वापतेयम् इति शब्दः। स्वापतेयम्। स्वापतेयम् इत्युक्ते किमस्ति? स्वपतौ साधु अर्थात् स्वपत्युः लाभदायकं धनं। स्वपत्युः लाभदायकं धनम् इत्यर्थे किं भवति? यथा पत्न्याः हस्ते किञ्चित् बहु धनमस्ति तत् पत्युः कृते स्वपत्युः कृते लाभाय भवति। तर्हि अन्यस्य पत्युः कृते लाभाय भवति चेत् न भवति। स्वपतेयं धनम् इत्यर्थः। स्वपते अन्यथा पतेयम् इति वक्तव्यमासीत्। किमर्थं स्वापतेयम् इत्युक्तं? तर्हि स्वापतेयम् इति आचार्यः अपि किञ्चित् कामेडी मध्ये मध्ये स्थापयति। स्वपतिः स्वपतेः स्वपतौ साधु इति। तत्र स्वशब्दस्य प्रयोगः किमर्थं कृतः इति मम क्वश्चन् मार्क् अस्ति। पति इति स्व एव भवति खलु। अस्तु, अग्रे गच्छामः। सभायाः यः इति अग्रिमं सूत्रं। सरलसूत्राणि तद् बहु रूटीन् मध्ये गच्छति इति कृत्वा किञ्चित् उत्साहः बोर् मा भवेत् इति कृत्वा किञ्चित् उक्तवान्। सभायाः यः। सभायाः यः। सभायाः यः इति। सभायाः यः इति किमपि नास्ति। तत्रापि एवमेव सभाशब्दात् यः प्रत्ययः भवति तत्र साधु इत्यर्थे। तत्र साधुः इत्यर्थे किं भवति? सप्तम्यन्त समर्थ सभाशब्दात् साधु इत्यर्थे यः वयं वदामः एते सर्वे शब्दाः अस्माकं नित्यजीवने प्रयुज्यमानाः शब्दाः। सभ्यः इति वयं वदामः। अरे अयं सभ्यः अस्ति। सभ्यः इत्यस्य कथं निष्पत्ति पश्यतु। एतत् सूत्रं सभायाः यः इत्युक्ते सभायां योग्यः सभ्यः। सभायां योग्यः सभ्यः। सभायां साधु इति योग्यः इत्युक्ते सभायां साधु इत्यर्थे सभाशब्दात् यः प्रत्ययः आकारलोपः सभया सभ्य। समानतीर्थे वासी।
समानतीर्थे वासी यदा एक हॉस्टेल मध्ये ये निवासं कुर्वन्ति ते सतीर्थ्याः समानतीर्थं नाम गुरुकुलम् इत्यर्थः न तीर्थं नाम गुरुकुलं यदा एतेन कारणेन भवन्तः यदा निरञ्जनः अस्ति भवती अस्ति सिमरन् अस्ति सर्वदा सतीर्थ्याः किमर्थम् एकस्मिन् गुरुकुले निवसन्ति समानतीर्थे वासी इति साधु इति साधु इति नास्ति अपूर्वम् उक्तं तत्र 105 पर्यन्तमेव साधु इति आसीत् तदनन्तरं नास्ति तत्र इति अनुवर्तते सप्तमी अनुवर्तते तत्र इति अनुवर्तते तत्र समानतीर्थे तत्र इति अनुवर्तते साधु इति निवृत्तं तत्र किमस्ति समानतीर्थशब्दाद् सप्तम्यन्ताद् वसति इत्यर्थे यत् स्यात् इति अर्थः समानतीर्थे वसति इति तत्र एकगुरु तस्य गृहे वसति इति समानगुरुकुले एकस्य गुरोः सकाशं पठित्वा समाने तीर्थे वसति इति तीर्थं नाम गुरुकुलम् इत्यर्थः अत्र तर्हि तत्र समानतीर्थ इति भवति या समान इत्यर्थे स इति प्रयोगः तत्र एकं सूत्रमस्ति षष्ठाध्यायस्य तृतीयपादे तीर्थे ये इति एकं सूत्रमस्ति तस्य आधारेण तत्र समानशब्दस्य स्थाने स इति आदेशः भवति भवन्तः द्रष्टुं शक्नुवन्ति भवतां हस्ते मोबाइल मध्ये ऐप् अस्ति चेत् तत् सूत्रम् एकवारं पश्यन्तु किमस्ति सूत्रं तीर्थे तीर्थे ये एकनिमिष तीर्थ्यामपि तं सम्यक् न स्मरामि तीर्थे ये राइट तीर्थे उत्तरपदे यादौ प्रत्यये विवक्षिते समानस्य सह स्यात् इति सूत्रार्थः किमस्ति तीर्थे उत्तरपदे यादौ प्रत्यये विवक्षिते समानस्य सह स्यात् इति सूत्रार्थः समानशब्दस्य समान इत्यस्य स्थाने स आदेशः भवति अस्तु भवन्तः एतत् स्थापयतु सर्वेषां मोबाइल मध्ये कौमुदी एकवारं तद् भिन्न भिन्न कौमुदी अस्ति तत्र योग्यं स्वीकरोतु बहवः बहु कौमुदी ऐप्स् सन्ति परन्तु किञ्चित् उत्तमं यदि भवति सः मदन मोहन झा इति सः तु सर्वत्र कृतवान् अस्ति तस्य तु बहु अस्ति समानतीर्थशब्दाद् सप्तम्यन्ताद् वसति इत्यर्थे यत् स्यात् इत्यर्थः तत्र वसतु एक तत्र समाने अस्तु स इदानीं सतीर्थ य अन्तिमयकारस्य लोपः सतीर्थ्य तीर्थशब्दस्य वस्तुतः कोशेषु भिन्न भिन्न अर्थे सः शब्दः प्रयुक्तः अस्ति केवलम् एकस्मिन् शब्दे एव तीर्थशब्दस्य तथा नास्ति तत्र भिन्न भिन्न अर्थे सः शब्दः प्रयुक्तः अस्ति तत्र अत्र तु एतस्मिन् अर्थे अस्ति वसति इति वासी समाने तीर्थे अर्थात् गुरौ वसति इति सतीर्थ्यः इति अत्र तस्य विवरणं दत्तमस्ति तीर्थशब्दस्य शास्त्रम् इत्यपि अर्थः अस्ति तीर्थशब्दस्य यज्ञः इत्यर्थः अस्ति तीर्थशब्दस्य क्षेत्रम् इत्यर्थः अस्ति तीर्थमिति उपायः अस्ति घाट् अस्ति तीर्थजलम् इति वदति खलु वयं मन्दिरेषु तीर्थम् इति वदामः तदस्ति अनन्तरं पात्र गुरु मन्त्री नारीरजः तीर्थशास्त्राध्वर क्षेत्रो पाथ नारीरजस्सु च अवतारर्षिजुष्टाम्भु पात्रोपाध्याय मन्त्रिषु इति मेदिनीकोशे एतावतां शब्दानां विवरणमस्ति तीर्थे शास्त्राध्वर क्षेत्रो पाय नारीरजस्सु च अवतारर्षिजुष्टाम्भु पात्रो पात्र उपाध्याय मन्त्रिषु इति एवं भिन्न भिन्न अर्थे एतस्य प्रयोगः अस्ति इति कुत्र उक्तं मेदिनीकोशः तर्हि अग्रिमं सूत्रं
किमस्ति अग्रिमं सूत्रं समानोदरे शयित ओच उदात्तः इति समाने उदरे सोदर्यः इति शब्दः भवति भ्राता तत्र समानोदरे शयित ओच उदात्तः इति अग्रिमं सूत्रम् समानोदरे शयिते च ओ च उदात्तः इति तत्र इति अनुवर्तते यत् इति अनुवर्तते तद्धिताः इति अनुवर्तते ज्ञापयति तत् सर्वं यथा भवति सप्तमी समर्थ समानोदर प्रातिपदिकात् शयिते इत्यर्थे यत् प्रत्ययः भवति भवन्तः वदन्ति खलु सगा भाई इति वदति खलु तस्मिन् अर्थे समानोदर्यः भ्राता इति समानोदर्यः भ्राता यदा उत्तम एकः नवीनः शब्दः भवति भ्राता इति वदति सर्वे भ्रातरः परन्तु तथा विशिष्टं वक्तव्यं सगा भाई इति वक्तव्यं तर्हि एतद् वक्तव्यं समानोदर्यः भ्राता इति समाने उदरे शयितः स्थितः इत्यर्थे समानोदर्यः इति शब्दः समानोदर शब्दात् सप्तम्यन्तात् शयितः यत् स्यात् ओकारस्य उदात्त इत्यर्थः तत्र ओकारस्य उदात्तत्वं भवति ओकारस्य उदात्तः भवति इत्यर्थः ओकारवर्णः तत्र अस्ति तस्य तत् स्वरनिमित्तं तत्र उक्तमस्ति ओकारस्य किं भवति उदात्तत्वं भवति समानोदर शब्दः समानोदर शब्दात् यत् प्रत्ययः समानोदर शब्दात् यत् प्रत्ययः समानोदर यत् समानोदर शब्द आकारस्य लोपः अन्तिमाकारस्य लोपः अन्त्यवर्णस्य समानोदर समानोदर्या समानोदर्य समानोदर्य इति शब्दः तत्र किमस्ति अग्रिमम् अन्तिमं सूत्रम् एतस्मिन् प्रकरणे सोदराद्यः सोदराद्यः समानोदरं तज्जातम् समानोदर्यः सोदराद्यः तत्र किमस्ति सप्तम्यन्तात् शयित इत्यर्थे इति शेषः तत्र सोदर शयितः इति अनुवर्तते अत्र शयितः इति अनुवर्तते समाने उदरे शयितः समानः अर्थः समानोदर्यो भ्राता स एव अर्थः सोदर्यः अपि स एव अर्थः अस्तु तत्र कथमस्ति इति पश्यामः सोदरशब्दः यः प्रत्ययः सोदर्य इति शब्दः भवति सोदर्य सोदराद्यः तत्र वस्तुतः पूर्वसूत्रादपि एतद् भवितुम् अर्हति परन्तु अत्र स्वरभेदः अस्ति खलु तत्र स्वरस्य विषयः अस्ति इति कृत्वा एतद् भिन्नं कृतम् अन्यथा एकदेशविकृतन्यायेन एतद् अत्रापि भवितुम् अर्हति परन्तु यत् प्रत्ययः अस्ति खलु उभयमपि समानोदरः सोदरः तत्र अधिकभेदः नास्ति एकदेशविकृतन्यायेन एकदेशविकृतम् अनन्यवत् इति सूत्रेण नियमेन अत्रापि कर्तुं शक्यते परन्तु तत्र कश्चन स्वरनियमः भिन्नः अस्ति तत्र ओकारस्य उदात्तत्वविधिः अस्ति अत्र तथा नास्ति तेन कारणेन एतद् भिन्नं भिन्नं कृतम् सोदरशब्दः सहोदरशब्दः समानार्थे एव भवति समानोदर्यः सोदर्य
सगर्भ्य सहजा एते सर्वे शब्दाः समानार्थे समानोदर्य सोदर्य सगर्भ्य सहज इति एते सर्वे शब्दाः तत्र समानार्थक प्रयुक्ताः सहोदरः इत्यपि अस्ति यत्र भ्राता सहोदरः इति रामायणे अस्ति यत्र भ्राता सहोदरः इति अर्थः प्राग्वत् इति तद्धिते चतुर्थस्य चतुर्थपादे प्राग्हितीय प्रकरणं सम्पन्नम् इति अत्र एकं प्रकरणम् अत्र समाप्तम् अभवत् तेन इदानीं वयं एकः महत्वपूर्णः भागः एषः किमस्ति इत्युक्ते चतुर्थाध्यायः समाप्तः इतोपि कानिचन सूत्राणि सन्ति तद् स्वरसम्बन्धी अस्ति तद् वस्तुतः वेदसम्बन्धी विषयः वैदिकानां भिन्नम् आचार्यः वैदिकस्वरप्रक्रिया इति चतुर्थ भागे पुस्तकस्य द्वितीयभागः तत्र अन्तिमभागे वैदिक स्वरप्रक्रिया इति आचार्यः तत्र विशिष्टं दत्तवान् तेन कारणेन तेषां सूत्राणाम् उल्लेखः अत्र न कृतः कानिचन सूत्राणि सन्ति तत्र अवशिष्टसूत्राणि तत् त्यक्तवान् अत्र तर्हि एवम् इदानीं वयं कुतः आरम्भं कृतवन्तः चतुर्थाध्यायस्य प्रथमपादः आसीत् प्रथमपादस्य किञ्चित् 90 किमपि सूत्रमासीत् एवं न 90तमं वा किमपि अस्ति खलु सम्यक् न स्मरामि परन्तु किञ्चित् मम तथा अस्ति आरम्भः नास्ति 441 नास्ति तावद् नास्ति किञ्चित् तथा अस्ति किमपि 4182 अर्थात् 80 सूत्राणि आहत्य 100 सूत्राणि एतस्य प्रकरणाध्यायस्य नास्ति परन्तु भवतां तद् चतुर्थाध्यायस्य प्रथमपादस्य कानि सूत्राणि सन्ति तानि अहं न स्मरामि इदानीं कः विषयः अस्ति इति कारणं पञ्चमाध्यायस्य किञ्चित् अनन्तरं षष्ठाध्यायस्य किञ्चिदपि मया पूर्वं पाठितमासीत् समासप्रकरणे समासप्रकरणं नाम पञ्चमाध्यायः किञ्चित् षष्ठाध्यायः च समासाश्रयप्रकरणम् इत्यादिकं तु षष्ठाध्याये भवति षष्ठाध्यायस्य प्रथमपादपर्यन्तं तदा वयं दृष्टवन्तः कारणं तत्र तत्पुरुषसमासप्रकरणम् इत्युक्ते तद् अहं स्मरामि तत्र किमस्ति तद् सर्वं द्वितीयाध्यायः किञ्चित् तत्र भिन्न अध्यायाः तत्र भवन्ति अस्तु तर्हि एतावत् कृत्वा इदानीं वयम् अग्रे गच्छामः तद्धिते छ यत् विधिप्रकरणम् इति तद्धिते छ यत् विधिप्रकरणम् अनन्तरम् अस्माभिः पञ्चमाध्यायः अपि तत्र पूर्णं करणीयमस्ति पञ्चमाध्यायस्य पूर्णपर्यन्तं पञ्चमाध्यायं पूर्णमस्ति अत्र आल्मोस्ट् पूर्णं भवति पञ्चमाध्यायस्य चतुर्थपादस्य वदामि सामान्यतः पञ्चमाध्यायं पूर्णं तद्धितप्रकरणमेव भवति किञ्चित् कदाचित् भवति न्यूनम् अन्तिमसूत्राणि स्वरसूत्राणि अन्यथा तु अहं चिन्तयामि पञ्चमाध्यायस्य पूर्णं करणीयं भवति सत्यं पञ्चमाध्यायस्य चतुर्थपादे 67 पर्यन्तम् अस्ति तत्र तद्धितप्रकरणं समाप्तं भवति इति स्वार्थिकप्रकरणमस्ति खलु स्वार्थिकप्रकरणं यत्र समाप्तं भवति तत्र तद्धितप्रकरणं समाप्तं भवति तदनन्तरं पुनः निरुक्तप्रकरणम् इति तद् अस्माकम् इदानीन्तन विषयः नास्ति निरुक्तप्रकरणम् इति 5 पुटानि सन्ति तावदधिकं किमपि नास्ति परन्तु स्वार्थिकप्रकरणपर्यन्तम् अस्माकं विषयः अस्ति इत्युक्ते इतोपि पञ्चमाध्यायं पूर्णं चतुर्थाध्यायः समाप्तः अस्तु पश्यामः परन्तु पञ्चमाध्यायः कम्पारिटिव्लि लघु अध्यायः अर्थात् किञ्चित् न्यूनं सूत्राणि सन्ति अधिकं सूत्राणि न सन्ति तद्धिते छयत् विधिप्रकरणम् इति अग्रिमं छप्रत्ययः यत् प्रत्ययः च विधीयते अत्र
छ प्रत्ययः यत् प्रत्ययः च विषयः अनुवर्तते तत्र तेन क्रीतम् इति सूत्रमस्ति अग्रे तेन क्रीतम् इति सूत्रपर्यन्तं तदेव प्राक् क्रीताच्छः इति तत्र अग्रिमं सूत्रं छ प्रत्ययस्य अधिकारः कदा पर्यन्तं तेन क्रीतम् इति सूत्रपर्यन्तं किञ्चित् 30 अधिकसूत्राणि सन्ति तत्र 30 सूत्रानन्तरं तत्र तेन क्रीतम् इति 1702 इति सूत्रपर्यन्तं किं भवति एतस्य छ प्रत्ययस्य अधिकारः तदा तावत्पर्यन्तं तत्र तेन क्रीतम् इति आरभ्य पुनः भिन्न भिन्न प्रत्ययाः भवन्ति तर्हि तावत्पर्यन्तं तु छ प्रत्ययः भवति तदेव तेन क्रीतम् इत्यतः प्राक् छ अधिक्रियते यत्तपि भवति यत् प्रत्ययः अपि भवति उभयमपि अत्र चर्चितं भवति प्राक् क्रीतात् छः क्रीतात् इत्यस्य कः अर्थः स्वीकर्तव्यः तेन क्रीतम् इति सूत्रं स्वीकर्तव्यम् अस्माभिः प्राक् क्रीतात् इत्यस्य तेन क्रीतम् इत्यर्थः तत्र स्वीकरणीयः इत्यतः प्राक् छ अधिक्रियते इति तत्र उक्त्वा अग्रे गच्छति उगवादिभ्यो यत् इति अग्रिमं सूत्रम् अधिकारसूत्रम् उक्तम् अधिकारसूत्रोत्तरम् उगवादिभ्यो यत् इति सूत्रम् उच्यते उगवादिभ्यो यत् इत्यत्र यत् प्रत्ययविधायकं सूत्रम् उभयमपि अस्ति इति अहम् उक्तवान् भवन्तम् उगवादिगणः उगवादिगणपठितशब्देभ्यः किं भवति उश्च गवादयश्च इति द्वन्द्वाद् पञ्चमी इति उगवादिभ्यः इति उगवादिभ्यः इति तत्र उक्तमस्ति उगवादिभ्यः यत् इति उश्च गवादयश्च इति तत्र द्वन्द्वाद् तत्र रूपं भवति अर्थात् उवर्णान्ताद् अनन्तरं गवादिगणपठितेभ्यः इति अर्थः तत्र तत्र एवमस्ति उगिद्वर्णग्रहणवर्जम् इत्युक्ते तत्र तत्र गवादि तत्र अस्ति तत्र उगवादिभ्यः इति गवादिगणः उगवादिभ्यः इति सूत्रमस्ति चेदपि